शनैश्चराय नमः। ॐ ह्रां ह्रीं ह्रौं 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 शनैश्चराय नमः। ॐ ह्रां ह्रीं
ह्रौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौ सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौ सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौ सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौ सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौ सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौ सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौ सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौ सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौ सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौ सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौ सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौ सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौ सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौ सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौ सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौ सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौ सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौ सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौ सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौ सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौ सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौ सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौ सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौ सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौ सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां
ह्रीं क्लौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां ह्रीं क्लौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां ह्रीं क्लौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां ह्रीं क्लौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां ह्रीं क्लौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां ह्रीं क्लौं सः शनैश्चराय नमः ॐ प्रां ह्रीं क्लौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां ह्रीं क्लौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां ह्रीं क्लौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां ह्रीं क्लौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां ह्रीं क्लौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां ह्रीं क्लौं सः शनैश्चराय नमः ॐ प्रां ह्रीं क्लौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां ह्रीं क्लौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां ह्रीं क्लौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां ह्रीं क्लौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां ह्रीं क्लौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः ॐ प्रां ह्रीं क्लौं सः शनैश्चराय नमः ॐ प्रां ह्रीं क्लौं सः शनैश्चराय नमः ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः